भगवते वासुदेवाय। श्रीशुक उवाच अथान्यदपि कृष्णस्य शृणु कर्माद्भुतं नृप। क्रीडानरशरीरस्य यथा सौभपतिर्हतः शिशुपालसखः शाल्वो रुक्मिण्युद्वाह आगतः। यदुभिर्निर्जितः सङ्ख्ये जरासन्धादयस्तथा। शाल्वः प्रतिज्ञामकरोत् शृण्वतां सर्वभूभुजाम्। अयादवीं क्ष्मां करिष्ये पौरुषं मम पश्यताम्। इति मूढप्रतिज्ञाय देवं पशुपतिं प्रभुम्। आराधयामास नृपपां सुमुष्टिं सकृद्ग्रसन्। संवत्सरान्ते भगवानाशुतोष उमापतिः। वरेण छन्दयामास शाल्वं शरणमागतम्। देवासुरमनुष्याणां गन्धर्वोरगरक्षसाम्। अभेद्यं कामगं वव्रेशयानं वृष्णिभीषणम्। तथेति गिरिशादिष्टो मयः परपुरञ्जयः। पुरन्निर्माय शाल्वाय प्रादात् सौभमयस्मयम्। स लब्ध्वा कामगं यानं तमोधाम दुरासदम्। ययौ द्वारवतीं शाल्वो वैरं वृष्णिकृतं स्मरन्। निरुध्य सेनया शाल्वो महत्या भरतऋषभ। पुरीं बभञ्जोपवनान्युद्यानानि च सर्वशः। स गोपुराणि द्वाराणि प्रासादाट्टालतोलिकाः। विहारान् स विमानाग्न्यान्निपेतुः शस्त्रवृष्टयः। शिलाद्रुमाश्चाशनयः सर्पा आसारशर्कराः। प्रचण्डश्चक्रवातो भूद्रजसाच्छादिता दिशः। इत्यर्द्यमाना सौभेन कृष्णस्य नगरे भृशम्। नाभ्यपद्यतशं राजं स्त्रिपुरेण यथामही। प्रद्युम्नो भगवान् वीक्ष्य बाध्यमाना निजाः प्रजाः। मा भैष्टेत्यभ्यधाद्वीरो रथारूढो महायशाः। सात्यकिश्चारुदेष्णश्च साम्बो क्रूरः सहानुजः। हार्दिक्यो भानुविन्दश्च गदश्च शुकसारणौ। अपरे च महेश्वासारथयूथपयूथपाः। निर्ययुर्दंशिता गुप्ता रथे भाश्वपदातिभिः। ततः प्रववृते युद्धं शाल्वानां यदुभिः सह। यथासुराणां विबुधैस्तुमुलं लोमहर्षणम्। ताश्च सौभपतेर्माया दिव्यास्त्रैरुक्मिणीसुतः। क्षणेन नाशयामास नैशन्तम इवोष्णगुः। विव्याध पञ्चविंशत्या स्वर्णपुङ्खैरयोमुखैः। शाल्वस्य ध्वजिनीपालं शरैः सन्नतपर्वभिः। शतेनाताडयच्छाल्वमेकैकेनास्य सैनिकान्। दशभिर्नेत्रेन्वाहनानि त्रिभिस्त्रिभिः। तदद्भुतं महत्कर्म प्रद्युम्नस्य महात्मनः। दृष्ट्वा तं पूजयामासुः सर्वे स्वपरसैनिकाः। बहुरूपैकरूपं तद्दृश्यते न च दृश्यते। मायामयं मयकृतं दुर्विभाव्यं परैरभूत्। क्वचिद्भूमौ क्वचिद्व्योम्नि गिरिमूर्ध्नि जले क्वचित्। अलातचक्रवद्भ्राम्यत्सौभं तद्दुरवस्थितम्। यत्र यत्रोपलक्ष्येत स सौभः सह सैनिकः। शाल्वस्ततस्ततो मुञ्चन् शरान् सात्वतयूथपाः। शरैरग्न्यर्कसंस्पर्शैराशीविषदुरासदैः। पीड्यमानपुराणेकः शाल्वो मुह्यत्परेरितैः। शाल्वानेकपशस्त्रौघैर्वृष्णिवीराभृशार्दिताः। न तत्यजूरणं स्वं स्वं लोकद्वयजिगीषवः। शाल्वामात्योद्युमान्नाम प्रद्युम्नं प्राक्प्रपीडितः। आसाद्य गदयामौर्व्याव्याहत्य व्यनदद्बली। प्रद्युम्नं गदया शीर्णवक्षस्थलमरिन्दमम्। अपोवाहरणात् सूतो धर्मविद्दारुकात्मजः।
लब्धसंज्ञो मुहूर्तेन कार्ष्णिः सारथिमब्रवीत् अहो असाध्विदं सूतयद्रणान्मेपसर्पणम् न यदूनाङ्कुले जातः श्रूयते रणविच्युतः विना मत्क्लीबचित्तेन सूतेन प्राप्तकिल्बिषात् किन्नु वक्ष्येऽभिसङ्गम्य पितरौ रामकेशवौ युद्धात् सम्यगपक्रान्तः पृष्टस्तत्रात्मनः क्षमम् व्यक्तं मे कथयिष्यन्ति हसन्त्यो भ्रातृजामयः क्लैब्यं कथं वीरतवान्यैः कथ्यतां वृधे सारथिरुवाच धर्मं विजानतायुष्मन् कृतमेतन्मया विभो सूतः कृच्छ्रगतं रक्षेद्रथिनं सारथिं रथि एतद्विदित्वा तु भवान् मया पोवाहितोरणात् उपसृष्टः परेणेति मूर्च्छितो गदया हतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे शाल्वयुद्धे षट्सप्ततितमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।